namo devyai mahadevyai shivayai satatang namaha namaha pragityai bhadrayai niyata pranatasmatam raudrayai namo nityayai gauryai dhatriyai namo namaha jasnayai chandrurupiniyai sukhayai satatang namaha kalyaniyai pranatavridhyai siddhyai kurmo namo namaha नैऋत्यै भूमृताङ्गलक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपालायै तारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु एतनित्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु इक्षुधारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु यक्षान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण शासिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्रान्तिरूपेण शासिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै दत्तिदेव्यै नमो नमः क्षितिरूपेण या कृष्णम् एतद्व्यत्य स्थिता जगत् नमस्तस्यै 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 नमो नमः।